सद्बुद्धय तदात्मानः तन्निष्ठा सत्परायणाः विद्याविनय सम्पन्ने ब्राह्मणे कविहस्तिने इहैव तैर्जुतः सद्गो येषां साम्ये स्थितं मनः प्रहृष्ये प्रियं प्राप्य नोदिते प्राप्य च प्रियम् बाह्यसत्त्वेन सक्तात्मा विन्द्यत्यात्मनि यस्सुखम् संस्पर्शज भोगाः दुःखयोनय एव ते शक्नोति हैव यस्योढुं प्राक्शरीरा विमोक्षणात् सुखोऽन्तरारामः तदान्तर्ज्योतिरेवयः प्रपञ्चे ब्रह्म निर्वाणं ऋषे क्षीणकल्मषाः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् स्पर्शात् कृत्वा बहिर्बाह्य चक्षुश्चैवान्तरो भ्रुवोः मध्येन्द्रिय मनोबुद्धिः मुनिर्मोक्षपरायणाः तपसां सर्वलोकमहेश्वरम् योगशास्त्रे कृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। ओम श्री कृष्ण